भवेत् उग्रनारायण झा महोदय वैदिक मंगलाचरण प्रस्तुति करिष्यति। नमो नमः। अस्वस्ति वाचनम्। हरि ओम। स्वस्ति नः इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु त्रिसद्यस्वामरुतः कृशनिमातरः शुभं यावानो विदितेषु जगमयः अग्निर्जिह्वा मनवः सुरचक्षसोमिषूनदेवा अवशागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा अस्थिरैरङ्गे तुष्टुवाग्वं सस्तनूभिर्भीषमिः देवहितं यदायुः शतमन्नो शरदुवन्ति देवा यत्रा नसश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिषितारयुगन्तो अदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातम् अदितिर्जनित्वम् द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्ति विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामां शान्तिरेधि यतो यतः समीहसे ततो न अभयं कुरु संनः कुरु प्रजाभ्यो न पशुभ्यः सुशान्तिर्भवतु। ॐ मूकं करोति वाचालं पङ्गुं लङ्घयन्ते गिरिं यत्कृपातमहं वन्दे परमानन्दं माधवम्। ॐ पूर्णं मदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। हरि ओम। शान्तिः शान्तिः शान्तिः। अति सुंदरम अति सुंदरम। भवान् सम्यक् रूपेण वैदिक मंगलाचरण प्रस्तुति कृतवान् इति गौरवस्य विषयः। ये आगतवती राज्ञी वर्मा महोदय सम्प्रति महोदय अस्ति। तर्हि मम अनुरोधम् अस्ति पिण्टु महोदय किञ्चित् विचारं प्रकटीकरोतु। पुनः विशिष्ट अतिथिरूपेण अस्माकं मध्ये उग्रनारायण झा महोदय भविष्यति, सः विचारं प्रकटीकरिष्यति। पुनः न इतः पूर्वं न पिण्टु महोदय। अयि भो सर्वे सदस्याः शृण्वन्तु। एतत् न शिबिरं यदि चलति तर्हि तु मम शिष्यः पिण्टु महोदयस्य योगदानम् अति महत्वपूर्णं। योजन कार्यम् एषः महोदय सम्यक् रूपेण करोति। यत् अहं दायित्वं ददामि सम्यक् रूपेण निर्वहणं करोति। मम कृते अपि गौरवस्य विषयः एषः मम शिष्यः। अहं हृदयेन आशीर्वादं ददामि। जीवने भवान् अति महत्वपूर्णं गच्छतु इति मम अपि सौभाग्यः। कारणं यदि वयं सर्वे मिलित्वा कार्यं न करिष्यामः तर्हि तु शिबिरं न चलिष्यति। अतएव सर्वे यदि हृदयेन ध्यानं दास्यति तर्हि सुन्दरं। पिण्टु महोदय। धन्यवादः महोदय। मम पूर्वे तारापाण्डे महोदय किमपि इच्छति वा? हस्तम् उत्थानं कृतवती वा कृतवान्? अस्तु। अहं सर्वेषां प्रति
अभिनन्दनं कृत्वा अद्य वयं जानीमः वयमत्र कस्य कृते अत्र सन्ति। अति हर्षस्य विषयः अस्ति वयम् उपस्थिताः सन्ति परम आदरणीयः संत शिरोमणिः गोस्वामी तुलसीदास दासः स्मृतिः अंतर्जालीय 10 दिशात्मक अंतर्राष्ट्रीय संस्कृत संभाषण शिविरस्य उद्घाटन समारोहः वर्तन्ते। एतत् शिबिरं 17 शिबिरं वर्तते। इतः पूर्वे जनवरी मासे मर्यादा पुरुषोत्तम प्रभु श्रीरामस्य उपरि शिबिरम् आसीत्। इति क्रमे यदि वयम् आदरणीयः सन्तः बाबा तुलसीदासः यदि स्मरणं न करणीयः तर्हि सम्यक् न अस्ति। अतः कः गोस्वामी तुलसीदासः? वयं जानीमः अस्माकं देशः भारतदेशः महापुरुषाणां साधूनां दार्शनिकाः नाम देशः अस्ति। तेषु यदि गुरूणां वा सन्तेषु आध्यात्मिक पक्षतः वा दार्शनिक पक्षतः वा मर्यादा पुरुषस्य उपरि यः रचनाकारः अस्ति तेषु महर्षि वाल्मीकि अनन्तरं यदि कोऽपि सन्तः अस्ति तर्हि गोस्वामी तुलसीदासः। तर्हि गोस्वामी तुलसीदासः प्रथम उपाधि अस्ति गोस्वामी। कः अस्ति गोस्वामी? इत्यस्य अर्थः किम् अस्ति? यः जनाः स्वः सम्पूर्ण इन्द्रियस्य उपरि नियन्त्रणं कृतवन्तः सः गोस्वामी भवति। अतः बाबा तुलसीदासः गोस्वामी वर्तते। संत शिरोमणि वयं वदामः संत शिरोमणि इत्यस्य अर्थः सम्पूर्ण सन्तेः शिरस्य मणिरूपेण यः वर्तते सः संत शिरोमणि। गोस्वामी तुलसीदासः समयः तु 16वीं शताब्दिः अस्ति। यदि एतस्य सन्तस्य उपरि जीवनस्य अन्वेषणं वयं कुर्मः तर्हि तत्त्वः आगतवान् एषः सन्तः सम्पूर्ण जीवनं प्रभु रामस्य उपरि समर्पित कृतवान्। अनेकाः ग्रन्थाः रचितवन्तः। यथा वयं सर्वे जानीमः अनन्यः ग्रन्थः अति प्रसिद्धः ग्रन्थः रामचरितमानस ग्रन्थः। एतेषु ग्रन्थेषु प्रभु श्रीरामस्य सम्पूर्ण जीवनस्य दर्शनम् अस्ति। रामचरितमानस मध्ये 7 अध्यायाः सन्ति। रामायण मध्ये तु 7 काण्डाः सन्ति किन्तु अत्र अध्यायः अस्ति। वयं जानीमः अधिकांशतः जनाः गृहे मध्ये रामचरितमानस वर्तते। यदि न अस्ति
तर्हि 11 फरवरीतः 21 फरवरीपर्यन्तम् अत्र तु चर्चा तु भविष्यति, किन्तु यदि ग्रन्थः प्रत्यक्षरूपेण गृहे भविष्यति तर्हि अति शोभनीय भविष्यति। अस्मिन् ग्रन्थे अनेकाः चौपायः प्रसिद्धाः सन्ति, यथा होई सोई जो राम राची राखा। प्रभु श्री रामस्य एतस्य अर्थः सर्वे जानीमः। एतस्य किम् अर्थः अस्ति इति ग्रन्थक्रमे हनुमान चालीसा अपि बाबा तुलसीदासः लिखितवान्। अति प्रसिद्धः, वयं सर्वे जानीमः, हनुमान भक्तः अस्ति। एकवारं बाबा तुलसीदासस्य भुजा मध्ये वेदना आसीत्। तर्हि वेदनास्य कृते, वेदनाः निवारणं कृते एषः सन्त महोदय हनुमान बाहुकः रचनां कृतवान्। अति रमणीयः गीतमस्ति। धन्यवादः महोदय। जयतु संस्कृतं, जयतु भारतम्। सुन्दरं सुन्दरं। भवान् सम्यक् रूपेण संक्षिप्तरूपेण स्पष्टरूपेण विचारं प्रकटीकृतवान्। इतः अनन्तरम् अस्माकं मध्ये स्वागत तु आवश्यकं, स्वागत भाषणम्। अतएव रागिनी वर्मा महोदय अस्माकं मध्ये अस्ति। अहम् अनुरोधं करोमि आगत्य विचारं प्रकटीकरोतु। सर्वेषां कृते नमो नमः। माननीय उद्घाटनकर्ता, प्रधान संरक्षक च डॉक्टर अनिल सिंह महोदय, गृह विभाग विशेष सचिव उत्तर प्रदेश, भवान् प्रतिदिनम् आगत्य शिविर सदस्यानां कृते उत्साहवर्धनं करोति। अहं हृदयेन भवतः स्वागतं करोमि। मुख्य अतिथि डॉक्टर मिथिलेश झा महोदय, वरिष्ठ संस्कृत प्रचारक, अहं हृदयेन भवतः स्वागतं करोमि। विशिष्ट अतिथि श्री धर्मेंद्रपति त्रिपाठी महोदय, संयुक्त निदेशक पेंशन उत्तर प्रदेश, अहं भवतः हृदयेन स्वागतं करोमि। सर्वदा कथयति स्वमेव वदतु। विशिष्ट अतिथि डॉक्टर अनिल कुमार चौबे महोदय, वरिष्ठ संस्कृत प्रचारक, श्री महेश मिश्र महोदय, वरिष्ठ पत्रकार साहित्यकार च, श्री उग्र नारायण झा महोदय, उपाध्यक्ष सचिव आधुनिक भव संस्कृत वद अभियान। सर्वेषां कृते अहं धन्यवादं करोमि, अभिनन्दनं करोमि। मुख्य वक्ता डॉक्टर श्री शैलेंद्र कुमार सिन्हा महोदय, वरिष्ठ प्रचारक, अहं हृदयेन भवतः स्वागतं करोमि। स्वरचित सुंदरम सुंदरम गीतं गायामि। डॉक्टर मृणाल झा महोदय, चेयरमैन रीजनल मेडिकल बोर्ड KVS बिहार, भवतः अहं हृदयेन स्वागतं करोमि। विशेष रूपेण अध्यक्ष डॉक्टर मुकेश कुमार ओझा महोदय, राष्ट्रीय
अध्यक्ष आधुनिको भव संस्कृतवद अभियान महासचिव विहार संस्कृत संजीवन समाज पटना भवान्तु सर्वदा संस्कृतं विकासार्थं चिन्तनं करोति अति सरल रूपेण संस्कृत वदनस्य कृते पाठदानं करोति अहं हृदयेन भवतः स्वागतं करोमि। मंच संचालनं श्री पिंटू कुमार महोदय राष्ट्रीय संयोजक आधुनिक भव संस्कृत वद अभियान भवानति सम्यक् रूपेण मंच संचालनं करोमि अहं हृदयेन स्वागतं करोमि। डॉक्टर किरण प्रकाश महोदय राष्ट्रीय प्रचार उपाध्यक्ष राष्ट्रीय प्रचारक अहं स्वागतं करोमि। श्री उग्र नारायण झा महोदय उपाध्यक्ष सचिव आधुनिक भव संस्कृत वद अभियान भवानां स्वागतं करोमि। मनीषा बोधरा महोदया सह संयोजिका झारखंड प्रांत आधुनिको भव संस्कृत वद अभियान डॉक्टर लीना चौहान महोदया राष्ट्रीय प्रबंधक आधुनिको भव संस्कृत वद अभियान सुषमा सी महोदया सर्वेषामहं स्वागतं करोमि। उपासना आर्या महोदया संस्कृत स्नातकोत्तर पटना विश्वविद्यालय जया भारती महोदया पटना स्नातकोत्तर पटना विश्वविद्यालय सर्वेषां कृते अहं स्वागतं करोमि। रामनाथ पांडे महोदय संस्कृत शिक्षक अनामिका कुमारी महोदया सुषमा सिंह महोदया सर्वेषां कृते अहम् अभिनन्दनं करोमि स्वागतं करोमि। संस्कृत संभाषण शिविर सदस्यानां कृते अभिनन्दनं करोमि स्वागतं करोमि। अद्य स्वागतं करोमि। अति गौरवस्य विषयः यत् संस्कृत वदनस्य कृते निरन्तरं 17 शिविर अन्तर्जालेन द्वारेण आधुनिको भव संस्कृत वद अभियान पक्षतः आयोजितं भवति आयोजितमस्ति। संस्कृतवदनं भारतीयानां कृते अति आवश्यकम् अस्ति। संस्कृत निरन्तरं संस्कृत संभाषणं शिविरम् अन्तर्जालेन द्वारेण आधुनिको भव संस्कृत अभियान पक्षतः आयोजितं भवति। संस्कृत वदनं भारतीयानां कृते अति आवश्यकम् अस्ति। जीवनस्य सर्व संस्कारेषु संस्कृत भाषायाः प्रयोगः अस्ति। वेदा रामायणं महाभारतं पुराणानि मनुस्मृति अर्थशास्त्रं सर्वे संस्कृति बोधका ग्रन्था मूल रूपेण संस्कृत भाषायाः लिखिता सन्ति। संस्कृतस्य गौरवं प्रति कस्यापि हृदये कोऽपि संशयः नास्ति। संत शिरोमणि गोस्वामी तुलसीदास विरचितं रामचरितं मानस जगति प्रसिद्ध अस्ति। गोस्वामी तुलसीदासस्य जन्म उत्तर प्रदेशस्य बांदा नगरे 1482 विक्रमी संवत्सरे अभवत्। अस्य जनकस्य नाम आत्माराम दुबे आसीत्। जनन्या नाम तुलसी देवी आसीत्। गोस्वामी तुलसीदास ही रामचरितमानस महाकाव्यस्य प्रणेता अस्ति।
अस्य भक्तिकालस्य प्रसिद्धं कवि आसीत्। इयं ग्रन्थं भारतस्य भारतीयानां च कण्ठभरणम् अस्ति। अनेन ग्रन्थं कवि शिरोमणि भारतीय संस्कृति संरक्षणं संरक्षणं कृतवान्। अस्मिन् रामचरितमानस ग्रन्थे श्रीरामस्य उदात्तं चरितम् उल्लिखितम् अस्ति। नाना पुराण निगम आगम सम्मतं स्वकीयं विचारं च अस्मिन् ग्रन्थे भाषाबद्धं कृतम्। समन्वयवादी साहित्यं सरल संस्कृत हिंदी भाषायां लिखितम्। इदं महाकाव्यम् अल्पज्ञमं बहुज्ञानां च कृते अनुशीलनीयम् अस्ति। मर्यादा पुरुषोत्तम श्री राम सर्वे जना अनुकरणीया सन्ति। अयं हि महाग्रन्थः लोकोपकार कलिकल्मष हन्ता च अस्ति। गोस्वामी तुलसीदास भक्ति कालस्य प्रसिद्ध कवि आसीत्। गोस्वामी तुलसीदासेन विरचिता ग्रन्था सन्ति रामचरितमानस, गीतावली, जानकी मंगल, पार्वती मंगल, हनुमान चालीसा इत्यादि कृष्ण गीतावली च आसीत्। अस्य रचनासु भक्ति भावनायां सर्वाधिकं समावेशं प्राप्यते। जयतु भारतं जयतु संस्कृतम्। सुंदरम सुंदरम अति सम्यक स्वागत भाषणं प्रस्तुति कृतवती राष्ट्रीय संयोजिका डॉक्टर रागिनी वर्मा महोदया। एषा महोदया गंगादेवी महाविद्यालय संस्कृत विभागाध्यक्षा निरन्तरम् आगत्य संस्कृत भाषायाः कृते चिन्तनं करोति, सर्वदा सहयोगं करोति। अहम् अति प्रसन्नः। एकवाक्यम् अहं कथितुम् इच्छामि। ये सदस्याः नूतनाः सन्ति, प्रथम शिविरं वा द्वितीय शिविरं वा तृतीय शिविरं ध्यानं दत्वा श्रवणम् अद्य उद्घाटन समारोह, अतएव चिंता न करणीया। न अवगच्छामि न अवगच्छामि, परन्तु ध्यानं दत्वा श्रवणं शनैः शनैः ज्ञानं वर्धनं भविष्यति। अस्माकं मध्ये उग्रनारायण झा महोदय अस्ति। अहम् अनुरोधं करोमि, उग्रनारायण झा महोदय स्वविचारं प्रकटीकरोतु। सर्वे सदस्याः शृण्वन्तु ध्यानं दत्त्वा, पलायनं मा कुर्वन्तु। वीडियो उद्घोटनं कृत्वा भवतु, कारणं न लाभः अधिकं। समापन समारोहे वयं जानीमः प्रतियोगिता भवति, प्रतियोगिता मध्ये पुरस्कारः अपि मिलति, प्रमाणपत्रम् अपि मिलति। पूर्व शिरस्य प्रमाणपत्रं 14 दिनाङ्के वा 15 दिनाङ्के प्रेषितं भविष्यति, चिन्ता न करणीया। न उग्रनारायण झा महोदय। नमो नमः महोदय। पिंटू महोदय एक मिनट अस्माकं समक्षे आदरणीयः अतिथयः आगतवन्तः। तेषु आदरणीयः डॉक्टर अनिल कुमार बक्सरिया महोदयः, आदरणीयः डॉक्टर धर्मेन्द्र पतित त्रिपाठी महोदयः, आदरणीयः हनुमादेश्वर महोदयः अपि आगतवान् महोदय। मिडाल महोदय भी आगतवान्? न, हनुमादेश्वर महोदय। हाँ, सुन्दरं। स्वागतं, सर्वे आगच्छन्तु। उग्रनारायण झा महोदय विचारं प्रकटीकुर्वन्तु। अहं सर्वेषां विशिष्ट अतिथीनां कृते स्वागतं करोमि। श्री जानकी वल्लभो विजयते वर्णानाम् अर्थसन्धानां रसानां छन्दसामपि मङ्गलानां च करचारो वन्दे वाणी विनायको भवानी शङ्करो वन्दे श्रद्धा विश्वासरूपिणो
याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तः स्थम् ईश्वरम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते सीताराम गुणग्राम पुण्यारण्यविहारिणो वन्दे विशुद्धविज्ञानो कवीश्वर कपीश्वरो उद्भवस्थितिसंहारकारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभाम् यन्मायावसुवर्ति विश्वमखिलं ब्रह्मादिदेवासुरा यत्सत्त्वाद्मृगेव भाति सकलं रज्जो यथा हे भ्रमः यत्पादप्लवम् एकम् एविहि भवाम्बोधिस्थितिसावतां वन्देऽहं तं शेषिकारणपरं रामाख्यामिशं हरिम् नानापुराणनिगमागम सम्मतं यदा नानापुराणनिगमागम सम्मतं यदा रामायणे निगदितं क्वचिदन्यतोऽपि स्वान्तः सुखाय तुलसी रघुनाथ गाथा भाषा निबंध मतिमन जुलमातिनीति अद्य सर्वत्र संस्कृतम एवं बिहार संस्कृत संजीवन समाज पटना तथा आधुनिको भव संस्कृतम वदा अभियान अंतर्गते भक्त शिरोमणि गोस्वामी तुलसीदास स्मृतो अंतर्जालीय अंतरराष्ट्रीय 10 दिवसात्मक संस्कृत संभाषण शिविरस्य अंतहीन श्रृंखला मध्ये निरंतर सप्तदश शिविरस्य प्रथम दिवसः अस्ति। अद्याहम् अस्मिन् अभियानस्य प्रधान संरक्षकः डॉक्टर अनिल कुमार सिंह महोदय प्रति हृदयेन आभारं प्रकटीकृत्वा बारंबारं नमस्कारं करोमि। अभियानस्य आधारस्तंभः मम गुरुप्रवरः डॉक्टर मुकेश ओझा महोदयः चरणारविन्दौ बारंबारं नमस्कारं करोमि। इद अनन्तरम् अभियानस्य सर्वेषां गुरूणां श्रेष्ठ जनानां प्रति नमस्कारं करोमि। अभियानस्य सर्वे सहभागिनां भगिन्यानां भ्रातरः प्रति नमो नमः। अद्याहं भारतीय संत श्रृंखला अंतर्गते भक्त शिरोमणि महाकवि गोस्वामी तुलसीदासः यह हिंदी साहित्येन सह भारतीय जनमानसस्य कवि आसीत् तस्य उपरि किंचित् वक्तुम् इच्छामि। एषः महान् विभूतयः तुलसीदासस्य अवतरणम् उत्तर प्रदेश तात्कालिक बांदा संप्रति चित्रकूट मंडले अंतर्गत राजापुर ग्रामे संवत 1554 श्रावण शुक्ला सप्तमी दिने अभुक्त मूल नक्षत्रे भाग्यवान दंपति हुलसी आत्माराम गृहे 12 मासेन गर्भे पश्चात अभवत्। अवतरण काले तस्य मुखात् रामः शब्दस्य उच्चारणम् अभवत्। तस्य मुखे जन्मकालतः 32 दन्ताः सन्ति। तस्य शरीरस्य आकारः 5 वर्ष बालकः सदृशे आसीत्। तस्य जनकः नाम आत्माराम दुबे तथा जनन्या नाम हुलसी आसीत्। जनन्या
अयम् अद्भुत बालकं दृष्ट्वा अमङ्गलस्य शङ्का कारणे भीतम् अभवत्। तस्मात् कारणात् शिशुवः स्वदासी माध्यमेन सा ससुराल प्रेषितवती। तदनन्तरं दिनं द्वय अस्मिन् संसारतः महाप्रयाणं कृतवती। दासी चुनिया वात्सल्य भावेन तस्य सेवा कृतवती, किन्तु देवात् कारणात् चुनिया अपि यत् तुलसीदासः सार्ध 5 वर्षाणि अभवत् तस्मिन् काले अस्य संसारतः शरीरं त्यक्तवती। अस्मिन् काले मां जगत जननी पार्वती तस्य बालकः उपरि दया कृत्वा ब्राह्मणी वेश धारणं कृत्वा प्रतिदिनं समीपे आगत्य स्वहस्तेन भोजनं कारयति। भगवान शंकरस्य प्रेरणाया संत श्री अनंतानंदनस्य प्रिय शिष्य श्री नरहरियानंद जी महाभाग अस्य बालकः स्वीकृतवान्। सो महाभाग तस्य नामकरणं रामबोला कृतवान्। सा तस्य यज्ञोपवीत संस्कारं कृतवान्। विना गुरु निर्देशेन सो बालकः गायत्री मंत्रस्य उच्चारणं कृतवान्। एतत् संस्कार दृष्ट्वा सर्वे जनाः आश्चर्यचकितम् अभवत्। स्वामी नरहरियानंद महाभागः तस्य बालकस्य वैष्णवस्य संस्कारं कृत्वा राम महामन्त्रस्य दीक्षा दत्तवान्। तदनन्तरं किञ्चित् दिवस पश्चात् गुरु शिष्य सूकर क्षेत्रे गतवन्तः। तत्र गुरु नरहरियानंद महाभाग तुलसीदासं रामस्य चरितं सर्वे श्रावयामः। तदनन्तरं तुलसीदास काशी आगतवान्। तत्र शेष सनातन जी समीपे 5-10 वर्षाणि अन्तर्गते वेद वेदांग व्याकरण ज्योतिष अध्ययनं कृतवान्। इतः अनन्तरं तस्य हृदये लोकवासना जागृतम् अभवत्। स विद्या गुरुणा आज्ञां प्राप्तं कृत्वा स्वजन्मभूमि आगतवान्। तत्र स्वः पितुः विधिपूर्वकं श्रद्धा संस्कार कृतवान् तथा तस्मिन् स्थाने अस्थायी रूपेण निवासं कृत्वा सर्वे जनानां मध्ये रामस्य चित्रणं कृतवन्तः। तस्य विवाह भारद्वाज गोत्रस्य एका सुन्दरी रत्नावली संगेन अभवत्। कथा अस्ति तुलसीदासस्य धर्मपत्नी रत्नावली स्वभ्राता सह मयके गतवती। तुलसीदास अपि तस्य अनुगमनं कृत्वा तस्याः गृहे गतवान्। एतस्मात् कारणात् तस्य भार्या धिक्कारयति कथितवती, मेरे हार मांस के शरीर में जितनी तुम्हारी आसक्ति है उससे आधी भी यदि भगवान में होती तो तुम्हारा बेड़ा पार हो गया होता। अस्य शब्दस्य प्रभाव तुलसीदास उपरि अभवत्। स तत्र न अस्थित्वा तत्क्षणे प्रस्थानं कृतवान्। प्रयागः आगत्य गृहस्थवेषः परित्यक्त्वा साधुवेषं धारणं कृतवान्। मानसरोवरस्य पार्श्वे काकभुशुण्डी महाभागस्य दर्शनम् अभवत्। तुलसी काशी स्थले रामस्य कथा कृतवन्तः। एवं प्रकारेण तदनन्तरं प्रेतः दर्शनं, प्रेतस्य आज्ञानुसारेण हनुमानस्य दर्शनं तथा हनुमानस्य कृपावशात् प्रभु श्री रामस्य दर्शनम् अभवत्। हनुमान जी चित्रकूट अंतर्गते किंचित कथितवान्। तत्र झांकी अत्र प्रस्तुत अस्ति। चित्रकूट की घाट पर भई संतन की भीड़, तुलसीदास चंदन घिसे तिलक देते रघुवीर। तुलसीदास भगवान रामस्य अद्भुत छवि दृष्ट्वा शरीरस्य ज्ञानम् अविस्मरणम् अभवत्। हनुमानस्य आज्ञानुसारेण तुलसीदासः अयोध्या गतवान्। एवं क्रमेण प्रयागे माघ मेला मध्ये बट वृक्ष अधः ऋषि प्रवरः भारद्वाज तथा यज्ञवाल्यकस्य दर्शनं
कृतवान्। तदनन्तरं शूकर क्षेत्रे तत्रतः काशी आगतवान्। काशीस्थले कवित्व शक्ति अस्फूर्णम् अभवत्। संस्कृते पदस्य रचना कृतवन्तः, किन्तु एक रात्रौ भगवान शिव तथा माता पार्वती सम्मुखे उपस्थित अभवत्। दर्शनं दत्तवन्तः। कथितवान् शिवशङ्करः कथितवान्, भवान् अयोध्याया गत्वा हिंदी भाषा काव्य रचना करोतु, मम आशीर्वादात् भवतः कविता सामवेद रूपेण फलवती भविष्यति। शिवशङ्कर आज्ञा शिरोधार्यं कृत्वा अयोध्याया आगतवान्। संवत् 1631 यत्र भगवान रामस्य शुभ जन्मदिनः आसीत्। रचना प्रारंभं कृत्वा 1633 मार्गशीर्ष अर्थात राम विवाहस्य दिवसे सप्तम काण्डानि सम्पूर्णम् अभवत्। एतस्मिन् काव्यस्य रचना काले 2 वर्षो 7 मासेन 26 द्वादश 6 दिनानि ग्रन्थस्य निर्माणम् अभवत्। इतः अनन्तरं भगवत आज्ञा पश्चात् तुलसीदास काशी आगतवान्। तत्र आगत्य स्वविरचित रामचरितमानस भगवान विश्वनाथ तथा जगज्जननी मां अन्नपूर्णा श्रावयान। तदनन्तरं रात्रौ काले विश्वनाथ मंदिरे रामचरितमानसं स्थापयित्वान् तथा मंदिरस्य कपाटं प्रातः काले यथा मंदिरस्य कपाटं दर्शनार्थं खुलितवान्, तस्य उपरि सत्यं शिवं सुंदरम अंकित आसीत् तथा भगवान शंकरस्य हस्ताक्षर अपि आसीत्। रामचरितमानसस्य चर्चा श्रुतवान् पंडित वर्गे। काशी मध्ये रामचरितमानसस्य चर्चा श्रुतवान् पंडित वर्गे ईर्ष्या उत्पन्नम् अभवत्। तस्मात् कारणात् पंडित समाज द्वारेण 2 चोरः पुस्तक ग्रहीतुं प्रेषितवान्, किन्तु तस्मिन् काले स्वयं भगवान राम तथा लक्ष्मण पुस्तकस्य रक्षणार्थं तत्र उपस्थितो आसन्। तस्य मनोहारी छवि दृष्ट्वा चोरस्य बुद्धि शुद्धि भूत्वा भगवान रामस्य स्मरणं कृतवन्तः। इतः अनन्तरं तुलसीदास चिन्तनं कृतवान्, मया कारणेन भगवन्तः कष्टम् अभवत्। स्वपुस्तकं स्वमित्र टोडरमल पार्श्वे रखित्वा अन्य प्रति अपि लिखितवान्। इदानीं पंडिते वर्गे केनोचित् उपायं न दृष्ट्वा श्री मधुसूदन सरस्वतीं पुस्तक अवलोकनं हेतुः दत्तवान्। श्री मधुसूदन सरस्वती पुस्तकं दृष्ट्वा अति प्रसन्नम् अभवत् तथा स्वविचारम् अपि उक्त पुस्तक उपरि उद्धृतवान्। आनन्दकानने हि अस्मिन् जंगम तुलसी तरुः कविता मंजरी भाति राम भ्रमर भूषिता। अस्मिन् आनन्दकानने तुलसीदासः चलन्तः तुलसी तरु सन्ति। तस्य कविता स्वरूप मंजरी अतीव सुंदरः अस्ति। तस्मिन् उपरि श्री राम रूप भ्रमरः सर्वदा भ्रमणं कृतवन्तः। संवत् 1680 श्रावण कृष्ण तृतीया शनिवासरे अस्ति घाटे गोस्वामी तुलसीदास राम रामं स्मरणं कृत्वा अस्य शरीरं त्यक्त्वा भगवत धामं गतवान्। भगवान श्री रामस्य प्रति महाकवि तुलसीदासस्य 12 ग्रन्थानि अस्ति। तस्मिन् मध्ये सन्ति। तस्मिन् मध्ये रामचरितमानस, विनय पत्रिका, वैराग्य संदर्पिनी, रामाज्ञा प्रश्नम, जानकी मंगलम, सत्सई पार्वती मंगलम, गीतावली ब्रज भाषा अंतर्गते अस्ति। कृष्ण गीतावली, वैरवे रामायणम, दोहावली, कवितावली, हनुमान बाहुक, हनुमान चालीसा सहित रामलला नहुषपि अति महत्वपूर्णं ग्रन्थाः सन्ति। उपरोक्त ग्रन्थानां मध्ये रामचरितमानसस्य स्थानं जगति प्रसिद्धम् अस्ति। अस्य रचनासु भक्ति भावनाया सर्वाधिकम् उद्धृतम् अभवत्।
भक्ति कालस्य प्रसिद्धं कवि रूपेण गोस्वामी तुलसीदासस्य स्थानं श्रेष्ठतरम् अस्ति। महाकवि तुलसीदासस्य रामचरितमानसान्तर्गते सप्तसोपानः सन्ति। तस्मिन् मध्ये बालकाण्डः, अयोध्याकाण्डः, समाप्तं अरण्यकाण्डः, करणीयम्। स्कन्धाकाण्डः, सुन्दरकाण्ड, लंकाकाण्ड तथा उत्तरकाण्डे सन्ति। रामचरितमानसस्य बालकाण्डस्य प्रथम भागः, अयोध्याकाण्डस्य मध्यभागः तथा उत्तरकाण्डस्य उत्तरभागः अति महत्वपूर्ण सन्ति। सकल सुमंगलदायक रघुनायक गुणगान सादर सुनहि जे तरहि भव सिंधु बिना जलयान। काम ही नारी प्यारी जिमी लोभ ही प्रिय जिमीदान। तिमि रघुनाथ निरंतर प्रिय लागहि मोहि राम। पुण्यम पाप हरम सदा सिद्ध करम विज्ञान भक्ति प्रदम। माया मोह मलापहम सुविमलम प्रेमाम्बुपूरम शुभम। श्रीमद्रामचरितमानसमिदं भक्त्या अवगाहन्ति ये ते संसार पतंग घोर किरणे दह्यन्ति नो मानवा। जय तु भारतम, जय तु संस्कृतम। नमो नमः महोदय। अति सुंदरम। भवन्तः पश्यन्तु केन प्रकारेण उग्रनारायण झा महोदयः विस्तृत रूपेण रामचरितमानसस्य गोस्वामी तुलसीदासस्य उपरि विचारं प्रकटीकृतवान्। मम तु न सर्वे सदस्याः ध्यानं दत्त्वा शृण्वन्ति। कः कथयति संस्कृत भाषा कठिना। यदि वयं सर्वे संस्कृते एव वदिष्यामः, विचारं करिष्यामः, तर्हि तु अवश्यमेव लाभः, श्रवणे लाभः। अयि भो सदस्याः, सर्वप्रथमः संस्कृतवदनस्य कृते श्रवणं श्रुत्वा अनुकरणं कृत्वा वयं वक्तुं शक्नुमः इति गौरवस्य विषयः। सम्प्रति गोस्वामी तुलसीदासस्य रामचरितमानसस्य उपरि चर्चा चलति। अस्माकं मध्ये विशिष्ट अतिथि रूपेण मुख्यातिथि रूपेण अस्ति श्री धर्मेन्द्रपति त्रिपाठी महोदयः। अहम् इच्छामि महोदय आगत्य स्वविचारं प्रकटीकरोतु। एषः अपि मम मित्रं धर्मेन्द्रपति त्रिपाठी महोदय संयुक्त निदेशक अस्ति पेंशन विभागे उत्तर प्रदेश सर्वकारे। हृदयेन अहं स्वागतं करोमि। सर्वेषां कृते नमो नमः। नमो नमः। अद्य संत शिरोमणि गोस्वामी तुलसीदास स्मृतौ अंतर्जालीय माध्यमेन 10 दिवसात्मक संस्कृत संभाषण शिविरे वयं सर्वे मित्रवर्याः सर्वे संस्कृतानुरागिणः प्रतिभागयामः इति हर्षस्य विषयः। सम्प्रति तु अयोध्यानगर्यां श्रीराम जन्मभूमि स्थाने निर्मितस्य भव्य राम मंदिरस्य यशगानं तु यत्र तत्र सर्वत्र गुञ्जीयमानम् अस्ति। लोकसभायामपि एतत् आधृत्य विशदचर्चाम् अभवत्। रामचरितमानसं विना देशस्य कल्पना तु भवितुं न अर्हति। सम्पूर्ण भारतवर्षः राममयं भूत्वा विश्वगुरुं भवितुं विकासस्य मार्गे त्वरितगत्या अग्रसरोऽस्ति, नास्ति इत्यस्मिन् संशयः। इत्यस्मिन् पुनीतकाले वयमपि संत शिरोमणि गोस्वामी तुलसीदास स्मृतौ संभाषण शिविरे प्रतिभागयामः इत्येतत् गर्वस्य विषयः। मम पूर्वं श्री उग्रनारायण झा महोदयेन गोस्वामी तुलसीदास विषये जीवन गाथां प्रति
विशद विचारं प्रकटीकृतवान्। अहम् अद्य किञ्चित् अस्वस्थोऽस्मि। एतेन कारणेन बहु सम्भाषणं कर्तुं न शक्नोमि, किन्तु अद्य नूतन शिविर सदस्यानां कृते एकम् अनुरोधं मम। प्रथमं तु श्रवणं, ध्यानं दत्त्वा श्रवणम् आवश्यकम्। पूर्ण एकाग्रचित्त भूत्वा श्रवणं कुर्वन्तु नूतन शिविर सदस्याः। एतत् मम अनुरोधम्। तत्पश्चात् स्वमस्तिष्के लघु लघु वाक्य विन्यास कृत्वा सम्भाषणस्य प्रयासं कुर्वन्तु। लघु लघु वाक्यं, न विशदवाक्यं, लघु लघु वाक्यं, श्रवणं कृत्वा कृत्वा सम्भाषणम् इति आवश्यकम्। एकम् अनुरोधं मम, लघु लघु वाक्येन विषयपरकं लघुवाक्यम् अहं कथयामि यत् तुलसीदासस्य जीवनगाथां प्रति लघु लघु वाक्यविन्यासं कुर्वन्तु। सम्भाषणं, स्वयमेव सम्भाषणं कुर्वन्तु। तत्पश्चात् द्रुतगत्या सम्भाषणं कर्तुं ते शक्नुवन्ति। एतद् मम अनुरोधम्। अहं श्वः पुनः शिबिरे आगत्य किञ्चित् वक्तुं इच्छामि। अहम् अद्य मुकेश ओझा महोदयेन निवेदनं करोमि यत् चर्चा अहम् अद्य शिबिरे सम्प्रति तु अक्षमः। जयतु संस्कृतं, जयतु भारतम्। अति सुंदरम, अति सुंदरम। भवान् आगत्य किंचित विचारं प्रकटीकृतवान् इति गौरवस्य विषयः। यदि न तेव चिन्ता न, भवान् तु प्रतिदिनम् आगच्छति, हृदये अस्ति संस्कृतं, वदनस्य कृते निरन्तरं शिबिरे भवति, पूर्वमेव आसीत्। अतएव यत् भवान् कथितवान् कि लघु लघु वाक्य निर्माणं करणीयम्, अति आवश्यकम् अस्ति शिबिर सदस्यानां कृते। द्वितीये, ध्यानं दत्त्वा श्रवणं। यदि वयं ध्यानं दत्त्वा श्रवणं करिष्यामः, तर्हि तु शनैः शनैः स्वमेव वदनस्य कृते इच्छा भविष्यति। अतः मम मित्रस्य विचारः अति सुन्दरम् अस्ति। स्वमेव सम्भाषणं करणीयं, लघु लघु वाक्यं वदनीयम्। अतएव मुख्यातिथि रूपेण मम मित्रं श्री धर्मेन्द्र पति त्रिपाठी महोदयः सम्यक् रूपेण विचारं प्रकटीकृतवान्। अहं हृदयेन प्रसन्नः अस्मि। अति सुन्दरं। कोऽपि चिन्ता न, भवान् स्वः परश्वः आगमिष्यति, वदिष्यति। सुन्दरम्। इतः अनन्तरम् अस्माकं मध्ये के सन्ति? पिण्टु महोदय, किञ्चित् दीपाङ्कर महोदय किञ्चित् वक्तुम् इच्छति किम्? दीपाङ्कर महोदय कलकत्तातः? न। आदरणीय डॉक्टर अनिल कुमार बक्सरिया महोदय।
अनिल कुमार बक्सरिया महोदय आगच्छतु। आगत्य भवान् तु गीतद्वारेण प्रेरणा ददाति, निरन्तरम् आगच्छति न। अतएव मम विचारः डाक्टर् अनिल कुमार चौबे महोदयः बक्सरिया महोदय आगत्य विचारं प्रकटीकरोतु गीतद्वारेण। अनिल चौबे बक्सरिया महोदय। महोदय अहमस्मि एव। सर्वेषां कृते नमस्कारः। नमस्कारः। अद्य तु पूर्वमेव गोस्वामी तुलसीदास कृते नमामि अहम्। अद्य गोस्वामी तुलसीदास स्मृतो 10 दिवसात्मकं शिबिरम् आरभते एव। अद्य 10 दिवसं चलिष्यति एव। मम शुभकामना अस्ति। अद्य संक्षिप्त जीवनोपरि अहं गीतमाध्यमेन वक्तुम् इच्छामि, गायामि एव। जयतु जयतु जय गोस्वामी, जयतु जयतु जय गोस्वामी, जय गोस्वामी, जय गोस्वामी, जयतु जयतु जय गोस्वामी। राजा पूरे जन्म भवत, राजा पूरे जन्म भवत, जयतु जयतु जय गोस्वामी। जनकात्मा माता हुलसी, जयतु जयतु जय गोस्वामी। गुरु नरहरि दास भार्या रत्नावली, गुरु नरहरि दास भार्या रत्नावली, जयतु जयतु जय गोस्वामी, जयतु जयतु जय गोस्वामी। अभुक्त मूल नक्षत्रे अभुक्त मूल नक्षत्रे जन्म भवत, जन्म भवत, जयतु जयतु जय गोस्वामी। रामस्य अन्यः साधकस्ति, रामस्य अन्यः साधकस्ति, जयतु जयतु जय गोस्वामी, जयतु जयतु जय गोस्वामी। मानस बिनय पत्रिका जानकी मंगलम, दोहावली हनुमान चालीसा, जयतु जयतु जय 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 गोस्वामी।
ब्रज भाषावधि उभा भाषा जयतु जयतु जय गोस्वामी जयतु जयतु जय गोस्वामी जय गोस्वामी जय तुलसीदास जयतु जयतु जय तुलसीदास हरे अनंत हरे अनंत हरि कथा अनंत जयतु जयतु जय गोस्वामी जय विधिनाथ होई हित मोरा करहूं सुबेगी दास मैं तोरा जयतु जयतु जय गोस्वामी जयतु जयतु जय गोस्वामी जय गोस्वामी जय गोस्वामी जयतु भारतम जयतु संस्कृतम। अति सुंदरम गीतम अति सम्यक विशिष्ट अतिथि रूपेण मम मित्रम अनिल कुमार चौबे महोदय आसीत् बक्सरिया महोदय एषः महोदय तु हृदय न गायति गीतम अते मनः लगति सर्वे सदस्याः प्रसन्नाः भवन्ति। अति सुंदरम मम अस्माकं मध्ये अनिल सिंह अस्ति महोदय न अनिल सिंह अस्ति अति सुंदरम इति अस्माकं कृते गौरवस्य विषयः। अस्य अभियानस्य प्रधान संरक्षकः डॉक्टर अनिल सिंह महोदय यह सम्प्रति उत्तर प्रदेश सर्वकारे विशेष सचिव रूपेण गृह विभागे अस्ति। अहं हृदयेन स्वागतं करोमि। आगच्छतु आगत्य शीर्ष सदस्यानां कृते संबोधनं करोतु उद्घाटनकर्ता रूपेण। स्वागतम् अनिल सिंह महोदय। ओम वर्णानां संघानां सारां छन्दसामपि मंगलानं च कर्तारौ वन्दे वाणिविनायकौ। अत्र समुपस्थितास्माकं मित्रवर्याः मुकेश झा महाभाग अनिल चौबे महोदय धर्मेन्द्र त्रिपाठी महोदय मिथिलेश झा महाभाग अन्ये सर्वे संस्कृत विद्वांसः संस्कृतानुरागिणः संस्कृताचार्याश्च अस्माकं कृते अतीव हर्षस्य विषयः यत् अस्माकं संस्कृत सम्भाषण शिबिरमिदं 17 संत शिरोमणि गोस्वामी तुलसीदास महाभागस्य स्मृतौ आरब्धं भवति। अस्य अद्य शुभारम्भः क्रियते। अस्माकं कृते अवसरायम् अतीव लाभप्रदः। वयं जानीमः यत् अस्माकं यत् वाल्मीकिकृत रामायणमस्ति तथा च रामस्य उपरि अनेके अन्ये अपि रामायणाः आध्यात्मिक रामायणादिका सन्ति। तान् सर्वान् अधीत्य सम्पूर्ण वेदानाम् अध्ययनं कृत्वा सर्वेषां साररूपं सरलरूपं तथा च स्वकीय भक्ति माध्यमेन पूर्णं कृत्वा कलियुगे अस्माकं गोस्वामी तुलसीदास महाभागेन रामचरितमानसम् अस्माकं कृते लिखितं यत् सर्ववेदानां सारभूतः वर्तते। यदि वयं रामचरितमानसं सम्यक् रूपेण अध्ययनं करिष्यामः तर्हि अस्माकं ज्ञानं सम्पूर्ण वेदानां शास्त्राणाम् उपनिषदां सर्वे अपि आध्यात्मिक ग्रन्थाः सन्ति तेषां सर्वेषां ज्ञानम् एकमात्र रामचरितमानस माध्यमेन वयं प्राप्तुं शक्नुमः। तथा च भक्तिभावः अपि सर्वातिशेते अस्मिन् रामचरितमानसे।
अतः अस्माकं सौभाग्यमिदं यत् संस्कृतशिबिरमिदं गोस्वामी तुलसीदास स्मृतौ आयोज्यते। तेन अस्माकं कृते महत्वपूर्णं योगदानं प्रदत्तं। पूर्वं वयं तस्य जीवनस्य उपरि किञ्चित् प्रकाशं प्रक्षेप्स्यामः। वयं जानीमः यत् गोस्वामी तुलसीदासस्य जन्म उत्तर प्रदेशे एव बांदा जनपदान्तर्गत राजापुर ग्रामे अभवत्। अद्यापि राजापुर ग्रामे तस्य जन्मस्थल्यां तस्य स्मारकाः इत्यादयः सन्ति। पुनश्च उत्तर प्रदेश सर्वकारेण राजापुरस्य विकासार्थं तत्र प्रयासः आरब्धः। यथा अस्माकं काशी अयोध्या आदि धर्मस्थलानां विकासः अभवत्, तथैव राजापुरस्य अपि विकासः उत्तर प्रदेश सर्वकारस्य लक्ष्ये समाहितं वर्तते। वयं तस्य जीवने पश्यामः यत् यदा तुलसीदासस्य जन्म अभवत् तर्हि तस्य मुखात् राम शब्दस्य उच्चारणम् अभवत्। इत्थं ज्ञायते यत् स रामस्य भक्तः आसीत्। एकस्मिन् एव जन्मनि सम्पूर्ण राम भक्ति प्राप्तुं कोऽपि नैव शक्नोति। जन्म जन्मान्तरस्य साधना यः प्रतिफलं भवति यत् ईदृशं राम भक्तः जन्म गृह्णाति। वयं तस्य जीवने पश्यामः यत् तस्य पत्न्याः प्रेरणा तस्य कृते अतीव उपयोगी अभवत्। तस्य पत्न्याः रत्नावत्याः प्रेरणां प्रदत्तं यत् यथा लोके आसक्तिः अस्ति, प्रेम अस्ति, तादृशी यदि भगवन्तं प्रति प्रेम भवेत् तर्हि भगवान् मिलितुं शक्नोति। शिक्षायाम् अस्माकं कृते अपि अतीव उपयोगी। यथा वयं संसारेण प्रेम कुर्मः तथैव भगवता सह अस्माभिः प्रेम करणीयम्। अनेन अस्माकं भगवत् प्राप्ति सरला भविष्यति। तुलसीदासेन रामचरितमानसस्य रचनां कृतं, यः सर्वशास्त्राणां साररूपः वर्तते तथा सर्वजनानां कृते सम्यक् रूपेण सरलतया बोधगम्यः वर्तते। तेन एव कथितं रामचरितमानसे यत् नाना पुराण निगमागम सम्मतं यद् रामायणे निगदितं क्वचित् अन्यतोऽपि स्वान्त सुखाय तुलसी रघुनाथ गाथां भाषा निबंधम अतिमंजुलम आतनोति। अर्थात रामचरितमानस रचनायां नाना पुराण निगम आगम सर्वशास्त्राणां तत्र समावेशः अस्ति। सर्वेषाम् अध्ययनं कृत्वा सारभूतं रामचरितमानसं लिखितं तुलसीदासेन। अस्य विषये सर्वप्रथम तो रामचरितमानसे मंगलाचरणं क्रियते तुलसीदासेन, यस्मिन् कथ्यते यत् वर्णानाम् अर्थसंहारां रसानां छन्दसामपि मंगलानां च कर्तारौ वन्दे वाणी विनायकौ। पुनश्च भवानी शंकरयोः वन्दनां करोति। भवानी शंकरौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां न पश्यन्ति सिद्धाः स्वान्तहस्तमीश्वरम्। अत्र स भवानी शंकरौ श्रद्धा विश्वासरूपिणौ कथित्वा अस्य आध्यात्मिकम् अर्थः अस्ति यत् यदा अस्माकं मध्ये श्रद्धा विश्वासः भविष्यति तर्हि एव तादृश अनुपाते एव अस्माकम् आध्यात्मिक उन्नति संभवः। श्रद्धा विश्वासं विना आध्यात्मिक उन्नति संभवा नास्ति। एतौ भवानी शंकरौ रूपौ वर्तन्ते। पुनः तेन कथितं यत् वन्दे बोधमयं नित्यं गुरुं शंकररूपिणं यमासितो योक्रोऽपि चन्द्र सर्वत्र वन्दते। सीताराम गुणग्राम पुण्यारण्य विहारिणौ वन्दे विशुद्ध विज्ञानौ कवीश्वर कपीश्वरौ। अत्र तेन कवीश्वर वाल्मीकि मुनिः अपि स्मरणं कृतं। पुनश्च हनुमन्तं स्मृत्वा पुनः कथ्यते तेन यत् उद्भव स्त्री संहारकारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं
रामवल्लभाम् यन्मायावस्वर्ति विश्वमखिलं ब्रह्मादिदेवासुराः यत् सत्त्वादमृषैव भाति सकलं रज्जौ यथा यहे भ्रमः यत् पादप्लवमेकमेव भवाम्बुधे तिरुषावताम् वन्दितम् अशेष सारणं परं रामातिरीशं हरे। तेन रामस्य चित्रणं कुर्वता कथ्यते यत् रामस्य पदः एव अस्माकं संसारसागरात् पारं कर्तुं नौकास्वरूपं वर्तते। राम रूपं नौकामेव आधृत्य वयं संसारसागरं सम्यक् रूपेण पारं कर्तुं शक्नुमः। इत्थं रामः अस्माकं आदर्शभूतः अस्ति। रामस्य जीवनचरितम् एव अस्माकं मार्गदर्शनं करोति। रामस्य एव चरितम् आधृत्य तस्मिन् उपरि चलित्वा वयं संसारसागरे सफला भवितुं शक्नुमः, संसारसागरं पारं कर्तुं शक्नुमः। इत्थं तुलसीदासेन रामस्य अनुगमनं कृते प्रबोधितवान्। वयं वाल्मीकि रामायणे दृष्टवन्तः यत् रामस्य चरितम् अस्माकं कृते कथं मार्गदर्शनं करोति, तथैव रामचरितमानसे वयम् एकैकमपि तस्य ज्ञानं सम्यक् रूपेण अवगम्य वयं स्वकीयजीवने प्रकाशस्तम्भरूपं रामायणं ध्यास्यामः। तदाधृत्य वयं स्वकीयं जीवनं सफलं करिष्यामः। तदाधृत्य एव अस्माकं स्वकीयं विकासः, देशस्य विकासः तथा सम्पूर्ण विश्वस्य विकासः सम्भविष्यति। मम शुभकामना वर्तते संस्कृतशिबिरमिदं सर्वेषां कृते अतीव लाभप्रदः स्यात्। सर्वे रामचरितमानसा तथा च तुलसीकृत अन्य ये धार्मिक ग्रन्थाः विनय पत्रिकादयः सन्ति तान् पठित्वा प्रेरणां गृहीत्वा च जीवने सफला भवन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अति सुंदरम। भवान् तु संक्षिप्त रूपेण बृहद रूपेण रामचरितमानसस्य उपरि विचारं प्रकटीकृतवान्। मूल भावः भवतः अस्ति भक्ति भाव प्रधान एषः ग्रन्थः। यदि वयम् ईश्वरं प्रति समर्पितं भवितुम् इच्छामः तर्हि रामचरितस्य अध्ययनम् अति आवश्यकम्। संत शिरोमणि गोस्वामी तुलसीदासः अतएव तुलसीदासस्य जीवनम् अस्माकं कृते अनुकरणीयम्। मम मित्रं तु स्पष्ट रूपेण कथितवान् प्रारम्भतः जीवन प्रारम्भे एव सः राम इति शब्द उच्चारणं कृतवान्, अर्थात् भक्तिपूर्ण जीवनम् आसीत् गोस्वामी तुलसीदासस्य। अतएव न सम्प्रति चर्चा चलति न रामचरितमानसस्य उपरि अर्थात् रामचरितस्य उपरि। अतएव रामवत् यदि वयं भविष्यामः तर्हि अस्माकं जीवनं सफलम्। अतएव न रत्नावल्याः उपरि न मम मित्रं कथितवान् न रत्नावली तु प्रेरणा दत्तवती, अर्थात् सांसारिक सुखम नास्ति, वास्तविक सुखम आध्यात्मिक सुखम। आध्यात्मिक सुखस्य कृते रामचरितस्य अध्ययनम् आवश्यकं। कारणं सम्पूर्ण ग्रन्थानां तु सारम् अस्ति, सारभूत रूपेण रामचरितमानसम्। मम मित्रस्य विचारम्। अतएव यदा विश्वासः भविष्यति तदा आध्यात्मिक जीवनं अतएव सर्वदा न रामवत् इव आचरणं करणीयं, रामवत् जीवनं भवेत्। रामचरितस्य अध्ययनम् अस्माकं जीवनम्। अन्य कृति अपि गोस्वामी तुलसीदासस्य अस्ति, विनय पत्रिका, कवितावली, दोहावली, न हनुमान चालीसा अन्य। अतएव जीवनं भक्तिमयं भवेत्। आध्यात्मिक सुखम एव मूल सुखम। मम मित्रस्य भावः अति सुन्दरम्। अतएव मम इच्छा अस्ति न राम स्तुति भवेत्। उपासना आर्या आगत्य रामचंद्र स्तुति प्रस्तुति करिष्यति। तदनन्तरम् अन्य महोदयस्य विचारः। उपासना आर्या। सर्वेषां कृते नमो नमः। श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणं नव कंज
कञ्ज मुख कर कञ्ज पद कञ्जारुणं श्रीराम श्रीराम श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीराम श्रीराम कंदर्प अगणित अमित छवि नव नील नीरज सुंदरम पट पीत मानहु तड़ित रुचि सुचि नौमि जनक सुतावरम श्रीराम श्रीराम भजु दीन बंधु दिनेश दानव दैत्य वंशनि कंदनम रघुनंद आनंद खंदे कौशल चंद दशरथ नंदनम श्रीराम श्रीराम सिर मुकुट कुंडल तिलक चारु उदारु अंग विभूषणम आजानु भुज सर चाप धर संग्राम जित खर दूषणम श्रीराम श्रीराम इति वदति तुलसीदास शंकर शेषमुनि जनरंजनम् मम हृदय कुंज निवास कुरु कामादित दल खल गंजनम श्रीराम श्रीराम श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम् नव कंज लोचन कंज मुख कर कंज पद कंजारुणम् श्रीराम श्रीराम। धन्यवाद। जयतु भारतम जयतु संस्कृतम्। अति सुंदरम इतःनन्तरम् अस्माकं मध्ये पाली विभागे मध्ये अस्ति बीडी महाविद्यालय। अहम् अनुरोधं करोमि। किं नाम पिंटू महोदय? अनिल जी नाम? हनुमतेश्वर कुमार सिंह। हाँ, आगच्छतु, हृदयेन स्वागतम् अहं करोमि। इति मम कृते गौरवस्य विषयः। बीडी कॉलेज पटना न पाली विभाग मध्ये अस्ति। आगच्छतु, स्वागतम्। सम्प्रति महोदय तु नास्ति। नास्ति, वो पूर्वम् आसीत् न? पूर्वे आसीत्। अच्छा, कोऽपि चिन्ता न। अन्य कोऽपि अस्ति विशिष्ट अतिथिरूपेण? न महोदय। सम्प्रति कोऽपि नास्ति। अति सुन्दरं, कोऽपि चिन्ता न। इतःनन्तरम् अस्माकं मध्ये कोऽपि शिविरसदस्याः वक्तुम् इच्छन्ति? पिंटू महोदय स्वमेव आगच्छतु। न, लीना चौहान महोदय अस्ति। महोदय किरण प्रसाद महोदय से स्वागत गीत नहीं सुनवाया आज। स्वागत गीत, अच्छा। किरण प्रकाश महोदय अस्ति? आम् महोदय। किरण प्रकाश महोदय आगत्य एकं सुन्दरं गीतं प्रस्तुतीकरोतु। किरण प्रकाश महोदय, एषा शारदा न पालिका महोदय न संस्कृत विभागाध्यक्षा। अहं हृदयेन स्वागतं करोमि। किरण प्रकाश महोदय। नमो नमः महोदय। सर्वेभ्यो नमो नमः। नमो नमः। भवती पूर्वशिबिरे न आसीत्, परन्तु सम्प्रति अस्ति न। गीतम् एकं प्रस्तुतीकरोतु सुन्दरम्। आम् महोदय। शिवपञ्चाक्षरस्तोत्रम् अस्ति महोदय, अहं करोमि।
नागेन्द्रहाराय त्रिलोचनाय क्षम्यतां महोदय। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दन चर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनाब्जवृन्द सूर्याय दक्षाध्वनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्यं मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय। तस्मै यकाराय नमः शिवाय। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय। धन्यवाद महोदय। अति सुन्दरं गीतम्। इतः अनन्तरं कश्यप अस्ति, प्रेमलता कश्यप। सम्प्रति तो महोदय नास्ति, पूर्वे आसीत्। लीना चौहान महोदय अस्ति महोदय। लीना चौहान महोदय भवती एकं गीतं प्रस्तुतीकरोतु। लीना चौहान, डॉक्टर लीना चौहान महोदय। जी महोदय, सर्वेभ्यो नमो नमः। महोदय मनसा सततं गायतु। सुन्दरं शिरस्य गीतमस्ति, अति सुन्दरम्। मनसा सततं स्मरणीयं वचसा सततं वदनीयं। मनसा सततं स्मरणीयं वचसा सततं वदनीयं। लोकहितं मम करणीयं लोकहितं मम करणीयं। न भोगभवने रमणीयं न च सुखशयने शयनीयम्। अहर्निशं जागरणीयं लोकहितं मम करणीयम्। मनसा सततं स्मरणीयं वचसा सततं वदनीयं। लोकहितं मम करणीयं लोकहितं मम करणीयम्। न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं। कार्यक्षेत्रे त्वरणीयं न च निजसौख्यं मननीयं। मनसा सततं स्मरणीयं वचसा सततं वदनीयं।
दुःखसागरे तरणीयम् कष्टपर्वते चरणीयम् विपत्तिविपिने भ्रमणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे तत्र मया सञ्चरणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम्। धन्यवाद महोदय। अति सुंदरम, अति सुंदरम। एकम गीतम सुषमा सिंह अस्ति किं? सुषमा सिंह न महोदय। तर्हि मम मित्रस्य गीतं भविष्यति अनिल सिंह महोदयस्य एकं गीतम्। अनिल सिंह महोदय। रामाष्टकम् अहं श्रावयामि निरन्तरम्। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिबालचन्दनं नमामि राममीश्वरम् नमामि राममीश्वरम्। मुनीन्द्रयज्ञकार्यकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्वाक्यकारिणं तपोवने विहारिणं करेषु चापधारणं नमामि राममीश्वरम्। कुरङ्गमोक्षसायकं जटायुमोक्षदायकं प्रविद्धकीर्षनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्घसम्मतिं निबद्धनिम्नगापतिं दशाश्च वंशसंशतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपिप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमो लक्ष्मणं नमामि राममीश्वरम्। हताखिलचलाभरं स्वधाम गीतनागरं जगत्तं दिवाकरं नमामि राममीश्वरम्। जयतु संस्कृतं जयतु भारतम्। अति सुंदरम गीतम, अति सुंदरम। इतनन्तरं धन्यवाद ज्ञापनं करिष्यति डॉक्टर किरण प्रकाश महोदय, राष्ट्रीय प्रचार सचिव। आधुनिको भव संस्कृतं वद। महोदय अद्य शीघ्रं समापनं भवति। शिविरं समापनं न, शिविर उद्घाटन समारोहस्य धन्यवाद ज्ञापनं। शीघ्रं महोदय, शीघ्रं शीघ्रं न, 10 वादनम् अभवत्। भवती तु गीतं पञ्चनिमेषं शेषः अस्ति महोदय। अतः तर्हि एकमन्त्रमपि शेषः अस्ति, चिन्ता मा करोतु। सुन्दरम्। किं भवती मध्ये डॉक्टर मृणाल झा महोदय नास्ति किं महोदय? नास्ति, सः चिकित्सकः अस्ति। एक ऑपरेशन कार्यम् अभवत्, तर्हि सः गतवान्। मया सह वार्तालापं कथित्वा। अस्तु महोदय। आधुनिको भव संस्कृतं वद अभियानस्य अन्तर्गते अन्तर्जालीय माध्यमेन निरन्तरं 17 शिबिरं गोस्वामी तुलसीदासस्य स्मृतौ अन्तर्राष्ट्रीय 10 दिवसात्मक संस्कृत संभाषण शिबिरस्य उद्घाटनम् अस्ति अद्य। उद्घाटनदिवसम् अस्ति अद्य। अस्मिन् उपलक्ष्ये अहं डॉक्टर किरण प्रकाशः
हृदयेन धन्यवादं ज्ञापयामि। सर्वप्रथमम् अहम् अस्य अभियानस्य उद्घाटनकर्ता प्रधान संरक्षक महोदयं प्रति हृदयेन धन्यवादं ज्ञापयामि। धन्यवाद महोदय। इतः अनन्तरं मुख्य अतिथिरूपेण वरिष्ठ संस्कृत प्रचारकः अपि अस्ति डॉक्टर मिथिलेश झा महोदयम् अहं हृदयेन धन्यवादं ज्ञापयामि। डॉक्टर मिथिलेश झा महोदयः अपि नास्ति महोदय सम्प्रति। अस्तु महोदय। इतः अनन्तरं वरिष्ठ संस्कृत प्रचारकः डॉक्टर अनिल कुमार चौबे महोदयम् अहं हृदयेन धन्यवादं ज्ञापयामि। धन्यवाद महोदय। इतः अनन्तरं वरिष्ठ संस्कृत प्रचारकः उग्रनारायण झा महोदयं प्रति अहं हृदयेन धन्यवादं ज्ञापयामि। वरिष्ठ संस्कृत प्रचारकः श्री शैलेन्द्र कुमार सिन्हा महोदयमपि अहं धन्यवादं ज्ञापयामि। अस्य अभियानस्य राष्ट्रीय संयोजिका डॉक्टर रागिनी वर्मा महोदयान् अहं हृदयेन धन्यवादं ज्ञापयामि। अस्य अभियानस्य राष्ट्रीय अध्यक्ष महोदयः मेरुदण्डः च डॉक्टर मुकेश कुमार ओझा महोदयम् अहं हृदयेन धन्यवादं ज्ञापयामि। धन्यवाद महोदय। अस्मिन्नेव क्रमे अहम् अस्य अभियानस्य धर्मेन्द्रपति त्रिपाठी महोदय। जी अस्तु महोदय, क्रमे अस्ति। अस्मिन्नेव क्रमे अहं पेंशन विभाग अधिकारी डॉक्टर धर्मेन्द्रपति त्रिपाठी महोदयमपि हृदयेन धन्यवादं ज्ञापयामि। संयुक्त निदेशक क्षम्यतां महोदय, अहं हृदयेन धन्यवादं ज्ञापयामि। धन्यवाद महोदय। अस्मिन्नेव क्रमे अस्य अभियानस्य राष्ट्रीय संयोजक सूत्रधारा च पिंटू कुमार महोदयमपि अहं हृदयेन धन्यवादं ज्ञापयामि। धन्यवाद महोदय। इतः परं शिविरसदस्यानाम् अपि अहं हृदयेन धन्यवादं ज्ञापयामि। धन्यवादः। सुन्दरं सुन्दरम्। इतः अनन्तरम् ऐक्यमन्त्रम् अस्माकं मध्ये प्रस्तुति करिष्यति BHU बनारस हिन्दू विश्वविद्यालयस्य स्नातकोत्तर छात्रा जया भारती। सर्वेषां कृते नमो नमः। ऐक्यमन्त्रम्। यं वैदिकामन्त्रद्विषः पुराणा इन्द्रं यममातरिष्वानमाहु वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्मशब्देन वेदितम् शैवायं शिवैर्भोजन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथा बौद्धजैना सत्रेयकालेति च श्रीकृष्णः शास्त्रेति केचित् कतिचित् कुमार स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीश्वरं स एक एव प्रभुरद्वितीय स एक एव प्रभुरद्वितीय। अति सुंदरम अद्य प्रथम दिवसः उद्घाटन समारोह दिवसः सम्यक् रूपेण अभवत्। उद्घाटन कार्यक्रमः निरन्तरं शिबिरं चलति। एतस्य मूल कारणम् अस्य अभियानस्य प्रधान संरक्षकः अनिल सिंह महोदयः। प्रधान संरक्षक ध्यानं सर्वदा भवति, केन प्रकारेण शिबिरं भवेत् निरन्तरम् आगत्य प्रेरणा ददाति। अतएव मूलाधारः प्रधान संरक्षकः, अतएव निरन्तरं शिबिरम् अग्रे गच्छति। पिंटू कुमारः अपि संयोजन कार्यं सुन्दररूपेण करोति। अन्य मित्राणि सन्ति। अनिल चौबे महोदय आगत्य गीतं मधुरं प्रेरणादायक गीतं प्रस्तुतीकरोति इति सौभाग्यः। धर्मेन्द्रपति त्रिपाठी महोदय निरन्तरम् आगत्य उत्साहवर्धनं करोति। अतएव अति गौरवस्य विषयः इति अस्माकं कृते गौरवस्य विषयः। अनेके सदस्याः शिविर सदस्याः सन्ति, ये अपि विद्वान् विदुष्याः
सन्ति निरन्तरम् आगच्छन्ति, आगत्य उत्साह न केवलम् उत्साहवर्धनं कुर्वन्ति, अन्य सदस्यानां कृते प्रेरणा अपि ददाति। नाम तु अधिकं न, सर्वनाम अहं कथितुम् असमर्थः न। अतएव शिविर सदस्याः ये सन्ति ते अपि न या ताः अपि हृदयेन सन्ति अस्माकं शिविरे। अतएव निरन्तरं शिविरं चलति, अग्रे अपि चलिष्यति निरन्तरं। कारणम् अस्माकम् एकमात्र उद्देश्यम् अस्ति, न केवलं भारतवर्षे जनाः वदन्तु संस्कृतं, सम्पूर्ण विश्वस्य जनाः वदन्तु संस्कृतम्। एक दिवस अवश्यमेव आगमिष्यति यत् शत सदस्याः भविष्यन्ति, समर्पित सदस्याः भविष्यन्ति इति अस्माकं शिविरस्य विशेषता। महिलायाः सदस्याः अधिकाः सन्ति। महिलाः यदि भवन्ति तर्हि तु कार्य शीघ्रं सफलं भवति। अतएव अस्माकम् उद्देश्यं मानव कल्याणस्य कृते कार्यं, भारतीय संस्कृतं प्रति समर्पितम्। अस्माकं जीवनम् आध्यात्मिक जीवनं भवेत्, एतस्य कृते कार्यं। लक्ष्यम् अति सुन्दरं, सहयोगम् अपि सम्यक् रूपेण मिलति। अतएव ये शिविरे सदस्याः सन्ति, अहं हृदयेन आभारं व्यक्तं करोमि, धन्यवादं ज्ञापयामि, स्वागतं करोमि। निरन्तरम् आगत्य संस्कृत भाषायाः कृते कार्यं तु करणीयं, परन्तु संस्कृत भाषा तु समृद्ध भाषा अस्ति। संस्कृत भाषायाः कृते न, स्वविकासस्य कृते, स्वजीवनस्य सफलतायाः कृते, आध्यात्मिक गुणस्य वर्धनस्य कृते वयं यदि आगमिष्यामः तर्हि सर्वगुण संपन्न वयं भवितुं शक्नुमः, रामवत् भवितुं शक्नुमः। अतएव संस्कृतज्ञानाम् उपरि शिविरं चलति। अस्य शिविरस्य विशेषता द्वयम्। सम्भाषण कृते तु वयं कार्यं करिष्यामः एव, वदामः एव, निरन्तरं वदामः, परन्तु नूतन विषय उपरि वदामः तर्हि नूतन शिविरं लगति। अतएव सदस्याः हृदयेन आगच्छन्ति। अतएव अयि भो सदस्याः, मा चिन्तनं कुर्वन्तु, त्रुटि अस्ति, अवगुणम् अस्ति, शनैः स्वमेव सुधारं भविष्यति। अत्र तु अनेके न, सुषमा सिंह अस्ति, उपासना आर्या अस्ति, न प्रेमलता कश्यप अस्ति, अनेके सदस्याः सन्ति। ये प्रथम शिविरतः, द्वितीय शिविरतः वा तृतीय चतुर्थ शिविरतः निरन्तरं सन्ति। नीना चौहान महोदय अस्ति, किरण प्रकाश महोदय अपि सप्तम अष्टम शिविरतः आगच्छन्ति। अतएव न संस्कृतज्ञानां संगठनस्य कृते, एकतायाः कृते, सम्पूर्ण विश्वस्य मानवस्य विकासार्थं कृते वयं कार्यं कुर्मः, करिष्यामः। अतएव लक्ष्यं सुन्दरं, विचारं सुन्दरं, तर्हि तु कार्यं सुन्दरं भविष्यति एव न। वयं तु जानीमः, एक अध्याय अस्ति रामचरितमानसे, सुन्दरकाण्ड। सुन्दरकाण्ड मध्ये न सर्वं कार्यं सुन्दरं। महावीरस्य न हनुमानस्य तु कार्यम् एतत् सुन्दरं कृतवान् न, तर्हि तु महत्वपूर्ण भक्तः अभवत् रामस्य। तथैव अयि भो सदस्याः, भवन्तः यदि भविष्यन्ति, भवन्तः भवत्यः तु हनुमानः इव सन्ति, चिन्ता कथम्। अतएव वयं सर्वे मिलित्वा न केवलं भाषायाः उत्थानस्य कृते, भारतीय संस्कृतेः कृते, अस्माकं विकासस्य कृते, स्वज्ञानवर्धनस्य कृते निरन्तरं संस्कृतं चिन्तनं। यत् सम्पूर्ण संसारे अस्ति तत् सर्वं संस्कृते अस्ति। जयतु भारतं, जयतु संस्कृतं, संस्कृत अग्रे गमिष्यति। अनिल सिंह महोदय नेतृत्वे वयं सर्वे स्मः, चिन्ता न। किं किरण प्रकाश महोदय समय अभवत्? 10 वादनम् अभवत् वा न अभवत्?